विश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थमहेश्वरं समस्त मानवाळि अभ्युदयमुनकु साधनभूतमुलैनटुवंटि वेदमुलनु वर्तमान प्रपंचान्नि महोग्र रूपमुगा पीडिस्तुन्नटुवंटि COVID-19 करोना व्याधिनि निर्मूलनार्थं तिरुमल तिरुपति देवस्थानमुलचे श्री वेंकटेश्वर भक्ति चानल द्वारा प्रसारं चेस्तू शारीरकमुगा मानसिकमुगा ప్రతి వ్యక్తిని ఆధ్యాత్మికముగా ఉత్తేజపరుస్తూ తమవంతు కృషిని నిర్విరామముగా కృషి చేస్తూ ఉన్నది. అందులో భాగముగా సుమారు 90 రోజుల నుండి నిర్విఘ్నముగా నిర్విరామముగా కృష్ణయజుర్వేద పారాయణ మొత్తం ప్రకృతి అంటే సంహిత బ్రాహ్మణ ఆరణ్య భాగములను ప్రసారం చేసింది. ఈ భాగములన్నీ పారాయణ మొత్తం ముగిసింది. ఈ పారాయణ కార్యక్రమం ఆపకూడదనేటువంటి ఒక కృత నిశ్చయంతో ఈ కృష్ణయజుర్వేదమునకు సంబంధించి వికృత భాగములన్నిటిని కూడా పారాయణ రూపంలో సమస్త ఆధ్యాత్మిక మానవాళి శ్రేయ సాధనము కొరకై ప్రత్యక్ష ప్రసారం చేయాలనేటటువంటి కృత నిశ్చయంతో ఈ రోజు నుండి కృష్ణయజుర్వేద జట అనేటటువంటి ఒక వికృతి రూపమైనటువంటి పాఠాన్ని ప్రసారం చేయనున్నది. ఈ పాఠ శ్రవణం ద్వారా సమస్త ప్రజలు వారి వారి అభీష్టములను పొందాలని కోరుకుంటూ జటాభాగములకు సంబంధించి సూక్ష్మంగా కొంత వివరణ ఇస్తూ ఉన్నాము. ప్రకృతి రక్షణ కోసం మహర్షులచే రచింపబడినటువంటి అనేక గ్రంథములు ప్రాతిశాఖ్య, వ్యాసశిక్ష, భరద్వాజ శిక్ష, కౌండిన్య శిక్ష అనేటటువంటి మొదలు అనేక వికృతి గ్రంథములు రక్షణ కోసం అతీంద్రియములైనటువంటి ద్రష్టలైనటువంటి మహర్షులచే సర్వకాల సర్వావస్థల యందు వైదిక శబ్దములు రక్షణ కోసం ఈ గ్రంథములు రచింపబడ్డాయి. ప్రళయ పర్యంతము ఈ శబ్దములు రక్షిస్తూ ఉన్నారు. ఈ విషయాన్ని ప్రస్తావిస్తూ యుగాంతే అంతరహితాన్ వేదాన్ సేతిహాసాన్ మహర్షయః లేభిరే తపసా అనుజ్ఞాత స్వయంభువ అనే ఈ ప్రమాణం ద్వారా వైదిక వాంగ్మయాన్ని వైదిక కర్మలను రక్షిస్తూ చతుర్దశ భువలమును పరిరక్షిస్తూ ఉన్నారు. కాబట్టి ఈ వికృతి పాఠములన్నీ వేద మూల పరిరక్షణలో భాగములే అగుచున్నవి. ఈ వికృతులు అన్నీ 8 విధములుగా ఉన్నాయి. జట, మాల, శిఖ, రేఖ, ధ్వజ, దండ, రథ, ఘన అనేటటువంటి 8 భాగములుగా వికృతి రూపంలో ఉన్నాయి. అష్టో వికృతయ ప్రోక్తా క్రమపూర్వా మనీషిభి అని మహర్షులచే ఈ వికృతి పాఠములన్నీ చెప్పబడ్డాయి. ఈ వికృతి పాఠములను పారాయణ చేసిన ఎడల ఏమి ప్రయోజనమో కూడా మనకి మహర్షులు అందించున్నారు. లక్షణజ్ఞస్తదాప్నోతి బ్రహ్మజ్ఞానం హి శాశ్వతం, లక్షణజ్ఞోహి విప్రాణాం సకలం భద్రమశ్నుతే అని. అంటే లక్షణాన్ని తెలిసి ఈ పాఠాలన్నీ చెప్పాలి అనేటువంటి విధానం మనకి ఇందులో కనిపిస్తూ ఉన్నది. ఈ ఇలా లక్షణం తెలిసి ఈ వేదాన్ని ఉచ్చరించడం వల్ల బ్రహ్మజ్ఞానాన్ని పొందుతాడనేటటువంటి అంశం మనకి ఇందులో తెలుస్తూ ఉంది. ఈ లక్షణజ్ఞోహి విప్రాణాం అంటే విప్రులు అందరిలోనూ కూడా లక్షణం తెలిసి అధ్యయనం చేయడం అనేటటువంటిది ఏదైతే ఉందో ఆ వ్యక్తి సకలమైనటువంటి భద్రాన్ని పొందుతాడనేటటువంటి అనే విషయాన్ని ఇక్కడ చెప్పబడుతోంది. అలాగే సంహితాచ పదంచాపి క్రమంచైవ జటాం పఠన్ లక్షణజ్ఞ తదాప్నోతి బ్రహ్మజ్ఞానం హి శాశ్వతం. మరొక శ్లోకం కూడా ఇలాగే ప్రకృతికి సంబంధించి వికృతి భాగములు 8 విధములుగా ఉన్నాయో చెప్పబడ్డాం. ఇప్పుడు సంహిత అనే భాగానికి 8 వికృతులు ఉన్నాయో ఒకసారి చూద్దాం. పదం, క్రమం, జట, ఘన ఈ విధంగా 8 భాగాల్ని పఠిస్తూ లక్షణజ్ఞుడై దాన్ని బ్రహ్మజ్ఞానాన్ని పొందుతాడు అనే విషయాన్ని ఈ శ్లోకం చెప్తూ ఉన్నది. ఇంకనూ కూడా ఈ జటాపారాయణాన్ని ప్రశంసిస్తూ యో జటామాత్రవిద్ బ్రహ్మ సంధిజ్ఞో విష్ణురుచ్యతే ఈశ్వర సర్వసంధిజ్ఞ ఇత్యేవ ఋషిభిరీరిత అని. అంటే జటామాత్ర పారాయణ చేత వాడు బ్రహ్మ సమానుడుగా, సంధిజ్ఞుడైనటువంటి వాడు విష్ణువుగా, సర్వసంధిజ్ఞును సంధిజ్ఞుడు ఈశ్వరుడుగా చెప్పబడుతున్నాడు. ఇంతటి ప్రాశస్త్యం ఉన్నటువంటి ఈ జటాభాగాన్ని పారాయణ చేయడం వల్ల శ్రీవారి అనుగ్రహంతో సమస్త ప్రజలు శ్రవణం చేసి సమస్త ఈతి బాధలను రుగ్మతలను దూరం చేసుకోవాలని ఆకాంక్షిస్తూ ఈనాటి జటాపారాయణని మొత్తం సముఖంగా ప్రారంభం చేస్తూ ఉన్నాము. అందరూ శ్రద్ధాభక్తులతో వినవలసిందిగా కోరుతూ ఉన్నాం. ఓం గణానాం త్వా గణపతి హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిః సీద సాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతీ
धीनाम वित्रियवतु आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवन देवी जुजुषाणा कृता जी शग्मान नो वाच मुषदी शृणोतु श्री गुरुभ्यो नमः हरि ओम इषेत्वा त्वेष इषेत्वा ऊर्ज ऊर्जेत्वा त्वोर्जे ऊर्जेत्वा त्वोर्ज ऊर्जेत्वा वायवो वायवस्त्वा त्वा वायवः वायवस्थस्थ वायवो वायवस्थ वायव उपायवस्थस्थो वायवः वायवस्थस्थो वायव उपायवस्थ वायव इत्युपा आयवः देवो देवस्थस्थ देवः देवो वो देवो देवो वः सविता सविता वो वस्सविता प्रप्रसविता सविता प्रार्पयत्वर्पयतु प्रप्रार्पयतु अर्पयतु श्रेष्ठतमाय श्रेष्ठतमायार्पयत्वर्पयतु श्रेष्ठतमाय श्रेष्ठतमाय कर्मणे कर्मणे श्रेष्ठतमाय श्रेष्ठतमाय कर्मणे श्रेष्ठतमायेति श्रेष्ठ कर्मणा कर्मणे कर्मणा आप्यायध्वं व्यायध्वमाप्यायध्वं व्यायध्वमग्नियः अग्नियः व्यायध्वं व्यायध्वमग्नियः अग्नियः देवभागं देवभागमग्नियः अग्नियः देवभागं देवभागमूर्जस्वतीरूर्जस्वतीर्देवभागं देवभागमूर्जस्वतीः देवभागमिति देवभागम् ऊर्जस्वतीः पयस्वतीः पयस्वतीरूर्जस्वतीरूर्जस्वतीः पयस्वतीः प्रजापतिः प्रजापतिः पयस्वतिः पयस्वतिः प्रजापतिः प्रजापतिरनमेवानमेवाः प्रजापतिः प्रजापतिरनमेवाः प्रजापतिरिति प्रजापतिः अनमेवा अयक्ष्मा अयक्ष्मा अनमेवा अनमेवा अयक्ष्माः यक्ष्मा मा यक्ष्मा अयक्ष्मा मा वो वो मा मा वा स्तेनो वो वस्तेनः ईशदेशतस्तेनस्तेन ईशदाघषगुंसोघषगुंसो माघषगुंसः घषगुंसो रुद्रस्य रुद्रस्याघषगुंसो घषगुंसो रुद्रस्य घषगुंस इत्यघाषगुंसः रुद्रस्य हेतिर्हेति रुद्रस्य रुद्रस्य हेतिः हेतिः परिपरि हेतिर्हेतिः परि वो वः परिपरि वः वृणक्तु वृणक्तु वो वो वृणक्तु वृणक्तु ध्रुवा ध्रुवा वृणक्तु वृणक्तु ध्रुवा अस्मिन् अस्मिन् ध्रुवा ध्रुवा अस्मिन् अस्मिन् गोपतौ गोपतावस्मिन् अस्मिन् गोपतौ गोपतौ स्यात् स्यात् गोपतौ गोपतौ स्यात् गोपताविति गोपतौ बह्वीर्बह्वी स्यात् स्यात् बह्वीः यजमानस्य यजमानस्य बह्वीर्बह्वीर्यजमानस्य यजमानस्य पशून् पशून् यजमानस्य यजमानस्य पशून् पशून् पाहि पाहि पशून् पशून् पाहि पाहीति पाहि यज्ञस्य घोषत् घोषत् यज्ञस्य यज्ञस्य घोषत् घोषदस्यसि घोषत् घोषदसि प्रत्युष्टम् प्रत्युष्टमस्यसि प्रत्युष्टम् प्रत्युष्टगो रक्षो रक्षः प्रत्युष्टम् प्रत्युष्टगो रक्षः प्रत्युष्टमिति प्रति उष्टम् प्रत्युष्टाः प्रत्युष्टा रक्षो रक्षः प्रत्युष्टाः अरातयो रातयः प्रत्युष्टाः प्रत्युष्ट अरातयः प्रत्युष्टा इति प्रति उष्टाः रातयः प्रप्रारातयो रातयः प्रेयमियं प्रप्रेयम् इयमगादगादियमियमगाधिषणाधिषणागादगाधिषणा बर्हिर्बर्हिर्धिषणाधिषणा बर्हिः बर्हिरच्छाच्छ बर्हिर्बर्हिरच्छा मनुना मनुनाच्छाच्छ मनुना मनुना कृता कृता मनुना मनुना कृता स्वधया स्वधया कृता कृता स्वधया विदष्टा विदष्टा स्वधया स्वधया विदष्टा स्वधयेति स्वधया ते ते विदष्टा विदष्टा ते ते वहन्ति वहन्त्या वहन्ति कवयः कवयो वहन्ति वहन्ति कवयः पुरस्तात् पुरस्तात् कवयः कवयः पुरस्तात् पुरस्तात् देवेभ्यो देवेभ्यः पुरस्तात् पुरस्तात् देवेभ्यः देवेभ्यः
भ्यो जुष्टं जुष्टं देवे भ्यो देवे भ्यो जुष्टं जुष्टमिहे जुष्टं जुष्टमिहे बरहिर बरहिर हे बरहिहि बरहिर आसदे आसदे बरहिर बरहिर आसदे आसदे देवानां देवानां आसदे आसदे देवानां आसदे इत्यासदे देवानां परिशोतं परिशोतं देवानां देवानां परिशोतं परिशोतमस्यसि परिशोतं परिशोतमसि परिशोतमिति परिशोतं असि वर्षवृद्धं वर्षवृद्धमस्यसि वर्षवृद्धं वर्षवृद्धमस्यसि वर्षवृद्धं वर्षवृद्धमसि वर्षवृद्धमिति वर्षावृद्धं देवबर्हिर्देवबर्हिरस्यसि देवबर्हिः देवबर्हिर्मामा देवबर्हिर्देवबर्हिर्मा देवबर्हिरिति देवबर्हिः मात्वा मामात्वा मान्वगन् वक्त्वा त्वान्वगन् मान्वगन् त्रियक् त्रियक् मामा त्रियक् त्रियक् पर्व पर्व त्रियक् त्रियक् पर्व पर्वते ते पर्व पर्वते राध्यासमो राध्यासं ते ते राध्यासम् राध्यासमाच्छेत्ता राध्यासमो राध्यासमाच्छेत्ता आच्छेत्ता ते आच्छेत्ता आच्छेत्ता ते आच्छेत्तेत्या आच्छेत्ता मामदे ते मारिषगो ऋषं मामारिषं ऋषं देव बरिहिर्देव बरिहि ऋषगो ऋषं देव बरिहि देव बरिहि शतवलुषगो शतवलुषं देव बरिहिर्देव बरिहि शतवलुषं देव बरिहिरिति देव बरिहि शतवलुषं बिभि शतवलुषगो शतवलुषं बि शतवलुषमिति शतावलुषं विरोह रोह विरोह सहस्रवलुषा सहस्रवलुषा रोह रोह सहस्रवलुषा सहस्रवलुषा बिभि सहस्रवलुषा सहस्रवलुषा बि सहस्रवलुषा इति सहस्रावलुषाः वयं बिभि वयं वयगो रुहेम रुहेम वयं वयगो रुहेम रुहेम पृथिव्याः पृथिव्या रुहेम रुहेम पृथिव्याः पृथिव्याः सम्प्रजः सम्प्रजः पृथिव्याः पृथिव्याः सम्प्रजः पाहि पाहि सम्प्रजः सम्प्रजः पाहि सम्प्रजः पाहि सुसम्भृता सुसम्भृता पाहि पाहि सुसम्भृता त्वा त्वा सुसम्भृता सुसम्भृता त्वा सम्भृतेति सुसम्भृता सगोसं त्वासं संभरामि भरामि सगोसं भरामि भराम्यदित्या अदित्यै भरामि भराम्यदित्यै अदित्यै रास्ना रास्नादित्या अदित्यै रास्ना रास्नास्यसि रास्ना रास्नासि इन्द्राण्या इन्द्राण्या अस्यसि इन्द्राण्यै इन्द्राण्यै सन्नहनगो सन्नहनमिन्द्राण्या इन्द्राण्यै सन्नहनम् सन्नहनम् पूषा पूषा सन्नहनगो सन्नहनम् पूषा सन्नहनमिति सन्नहनम् पूषा ते ते पूषा पूषा ते ग्रन्थिं ग्रन्थिं ते ते ग्रन्थिं ग्रन्थिं ग्रथ्नातु ग्रथ्नातु ग्रन्थिं ग्रन्थिं ग्रथ्नातु ग्रथ्नातु सह ग्रथ्नातु ग्रथ्नातु सह ते ससते मामा ते ते मा स्थादा मामास्थात् आस्थात् स्थादास्थात् स्थादिन्द्रस्येन्द्रस्य स्थात् स्थादिन्द्रस्य स्यत्वात्मेन्द्रस्येन्द्रस्य त्वा बाहुभ्यां बाहुभ्यां त्वा त्वा बाहुभ्यां बाहुभ्यामुदुत् बाहुभ्यां बाहुभ्यामुत् बाहुभ्यामिति बाहुभ्यां यच्छे यच्छ उदुत् यच्छे बृहस्पतेर्बृहस्पतेर्यच्छे यच्छे बृहस्पतेः बृहस्पतेर्मूर्ध्ना मूर्ध्ना बृहस्पतेर्बृहस्पतेर्मूर्ध्ना मूर्ध्ना हरामि हरामि मूर्ध्ना मूर्ध्ना हरामि हराम्युरुर्हरामि हराम्युरुर्वन्तरिक्षमन्तरिक्षमुरुर्वन्तरिक्षम् अन्तरिक्षमन्वन्तरिक्षमन्तरिक्षमनो अन्विहीह्यन्वन्विः देवङ्गमं देवङ्गममिः देवङ्गमं देवङ्गममस्यसि देवङ्गमं देवङ्गममसि देवङ्गममिति देवं
गवम असीत्यसी शुन्धत्भन्दैव्याय दैव्याय शुन्धत्भगो शुन्धत्भन्दैव्याय दैव्याय कर्मणे कर्मणे दैव्याय दैव्याय कर्मणे कर्मणे देवयज्ञायै देवयज्ञायै कर्मणे कर्मणे देवयज्ञायै देवयज्ञायै मातरिष्मनो मातरिष्मनो देवयज्ञायै देवयज्ञायै मातरिष्मनः देवयज्ञाय इति देवयज्ञायै मातरिष्मनो धर्मो धर्मो मातरिष्मनो मातरिष्मनो धर्मः धर्मोऽस्यसि धर्मो धर्मोऽसि द्यौरस्यसि पृथिव्यस्यसि पृथिवी पृथिव्यसि विश्वधाया अस्यसि विश्वधाया विश्वधाया असि विश्वधाया इति विश्वधायाः परमेण परमेण अस्यसि परमेण परमेण धाम्ना धाम्ना परमेण परमेण धाम्ना धाम्ना दृगोहस्व दृगोहस्व धाम्ना धाम्ना दृगोहस्व दृगोहस्व मा दृगोहस्व दृगोहस्व माह्वार्वार्मामाह्वाहार्वसूनां वसूनागुह्वार्वार्वसूनां पवित्रं पवित्रं वसूनां वसूनां पवित्रं पवित्रमस्यसि पवित्रं पवित्रमसि शतधारगो शतधारमस्यसि शतधारं शतधारं वसूनां वसूनागो शतधारगो शतधारं वसूनां शतधारमिति शताधारं वसूनां पवित्रं पवित्रं वसूनां वसूनां पवित्रं पवित्रमस्यसि पवित्रं पवित्रमसि सहस्रधारगो सहस्रधारमस्यसि सहस्रधारं सहस्रधारगो हुतो हुतः सहस्रधारगो सहस्रधारगो हुतः सहस्रधारमिति सहस्रधारं हुतस्तोकस्तोको हुतो हुतस्तोकः हुतो हुतस्तोकस्तोको हुतः द्रप्सो द्रप्सो हुतो हुतो द्रप्सः अग्नयेऽग्नये द्रप्सो द्रप्सोऽग्नये अग्नये बृहते बृहते अग्नये अग्नये बृहते नाकाय नाकाय बृहते बृहते नाकाय नाकाय स्वाहा स्वाहा नाकाय नाकाय स्वाहा द्यावा पृथिवीभ्यां द्यावा पृथिवीभ्यागु स्वाहा स्वाहा द्यावा पृथिवीभ्यावा पृथिवीभ्यागु सा द्यावा पृथिवीभ्यां द्यावा पृथिवीभ्यागु सा पृथिवीभ्यामिति द्यावा पृथिवीभ्या विश्वायुर्विश्वायुः सा सा विश्वायुः विश्वायुः सा सा विश्वायुर्विश्वायुः सा विश्वायुरिति विश्वा आयुः विश्वव्यजा विश्वव्यजा सा सा विश्वव्यजा विश्वव्यजा सा विश्वव्यजा इति विश्वव्यजाः विश्वकर्मा विश्वकर्मा सा सा विश्वकर्मा विश्वकर्मा सगोसं विश्वकर्मा विश्वकर्मासं विश्वकर्मेति विश्वकर्मा पृच्छ्यध्वं पृच्छ्यध्वगो सगोसं पृच्छ्यध्वं पृच्छ्यध्वमृतावरीः पृच्छ्यध्वं पृच्छ्यध्वमृतावरीः ऊर्मिणीर्मधुमत्तमा मधुमत्तमा ऊर्मिणीर्मधुमत्तमाः मधुमत्तमा मन्द्रा मन्द्रा मधुमत्तमा मधुमत्तमा मन्द्रा मधुमत्तमा इति मधुमत्तमाः मन्द्राधनस्य धनस्य मन्द्रा मन्द्राधनस्य सातये सातये धनस्य धनस्य सातये सातये सोमेन सोमेन सातये सातये सोमेन सोमेन त्वा त्वा सोमेन सोमेन त्वा त्वा तनच्मी लक्ष्मीन्द्रायेन्द्राय तनच्मी तनच्मीन्द्राय दधि दधीन्द्रायेन्द्राय दधि दधि विष्णो विष्णो दधि दधि विष्णो हव्यगो हव्यं विष्णो विष्णो हव्यं विष्णो इति विष्णो रक्षस्व रक्षस्व हव्यगो हव्यगो रक्षस्व रक्षस्वेति रक्षस्व कर्मणे वां वां कर्मणे कर्मणे वां देवेभ्यो देवेभ्यो वां वां देवेभ्यः देवेभ्यश्च केयगो शकेयं देवेभ्यो देवेभ्यश्च केयं शकेयं वेषाय वेषाय शकेयगो शकेयं वेषाय वेषाय त्वा त्वा वेषाय वेषाय त्वा प्रत्युष्टं प्रत्युष्टं त्वा त्वा प्रत्युष्टं प्रत्युष्टगो रक्षो रक्षः प्रत्युष्टं प्रत्युष्टगो
रक्षः प्रत्युष्टमिति प्रति उष्टम् रक्षः प्रत्युष्टाः प्रत्युष्टा रक्षो रक्षः प्रत्युष्टाः प्रत्युष्टा अरातयो रातयः प्रत्युष्टाः प्रत्युष्टा अरातयः प्रत्युष्टा इति प्रति उष्टाः रातयो धूर्धूररातयो रातयो धूः धूरस्यसि धूर्धूरसि धूर्वधूर्वास्यसि धूर्वा धूर्वधूर्वन्दम् धूर्वन्दम् धूर्वधूर्वधूर्वन्दम् धूर्वन्दम् धूर्वधूर्वधूर्वन्दम् धूर्वन्दम् धूर्वा धूर्वतन्दम् धूर्वधूर्वतम् यो यस्तन्दय्यः अस्मानस्मान् यो योऽस्मान् धूर्वति धूर्वत्यस्मानस्मान् धूर्वति धूर्वति तन्दम् धूर्वति धूर्वति तम् धूर्वधूर्वतन्दम् धूर्वा धूर्वयम् वयम् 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 धूर्वामो धूर्वामो वयम् वयम् धूर्वामः धूर्वामस्त्वन्त्वम् धूर्वामो धूर्वामस्त्वम् देवानाम् देवानाम् त्वन्त्वम् देवानाम् देवानामस्यसि देवानाम् देवानामसि सस्मितमगोऽसस्मितममस्यसि सस्मितमम् सस्मितमम् पप्रितमम् पप्रितमगोऽसस्मितमगोऽसस्मितमम् पप्रितमम् सस्मितममिति सस्मि ममृतमञ्जुष्टतमञ्जुष्टतमम् पप्रितमम् पप्रितमञ्जुष्टतमम् पप्रितममिति पप्रीतमम् जुष्टतमम् वह्नितमम् वह्नितमञ्जुष्टतमञ्जुष्टतमम् वह्नितमम् जुष्टतममिति जुष्टतमम् वह्नितमम् देवहूतमम् देवहूतमम् वह्नितमम् वह्नितमम् देवहूतमम् वह्नितममिति वह्नीतमम् देवहूतममः कृतमः कृतम् देवहूतमम् देवहूतममः कृतम् देवहूतममिति हृतमस्यस्य हृतमः कृतमसि हविर्धानगो हविर्धानमस्यसि हविर्धानम् हविर्धानन्द्रगोहस्व दृगोहस्व हविर्धानगो हविर्धानन्द्रगोहस्व हविर्धानमिति हविः धानम् गोहस्व मामा दृगोहस्व दृगोहस्व मामित्रस्य मित्रस्य क्वार्मित्रस्य त्वात्मा मित्रस्य मित्रस्य चक्षुषा चक्षुषा त्वा त्वा चक्षुषा चक्षुषा प्रप्रचक्षुषा चक्षुषा प्रेक्ष ईक्षे प्रप्रेक्षे क्षेमामेक्ष ईक्षेमा भेर्भेर्मामभेर्मामभेर्भेर्मासगोऽसं मामासं संवित्था वित्थाः सगो संवित्था मामा वित्था वित्था मामात्वामामात्वाहिगोऽसि वाताय वातायोरुर्वाताय वाताय देवस्य देवस्य वाताय वाताय देवस्य देवस्य त्वा त्वा देवस्य देवस्य त्वा सवितुस्त्वा त्वा सवितुः प्रसवे प्रसवे सवितुस्त विदुः प्रसवे रश्विनो प्रसवे प्रसवे अश्विनो वैदि प्रासवे बाहुभ्याम् बाहुभ्यामश्विनोरश्विनोर्बाहुभ्याम् बाहुभ्याम् पोष्णः पोष्णो बाहुभ्याम् बाहुभ्याम् पोष्णः बाहुभ्यामिति बाहुभ्याम् हस्ताभ्यागोहस्ताभ्याम् पोष्णः पोष्णो हस्ताभ्यामग्नये हस्ताभ्यागोहस्ताभ्यामग्नये जुष्टञ्जुष्टमग्नयेऽग्नये जुष्टम् जुष्टम् निर्निर्जुष्टञ्जुष्टन्निः वपामि वपामि निर्निर्वपामि वपाम्यग्निशोमाभ्यामग्निशोमाभ्याम् वपामि वपाम्यग्निशोमाभ्यामिदमिदमग्निशोमाभ्यामग्निशोमाभ्यामिदम् अग्निशोमाभ्यामित्यग्नि सोमाभ्याम् देवानाम् देवानामिदमिदम् देवाना देवानामिदमिदम् देवानाम् देवानामिदम् इदमुवो विदमिदमु नो न ऊनः सह नो न सह स्फात्यै स्फात्यै सह सह स्फात्यै स्फात्यै त्वा त्वा स्फात्यै स्फात्यै त्वा त्वा नारात्
धूत
अरातयो अवधूता अवधूता अरातयः अवधूता इत्यवा भूताः अरातयो अदित्या अदित्या अरातयो अरातयो अदित्या अदित्या स्वत्वगदित्या अदित्या स्वगे वगस्य धित्वक्वगसि अधिप्रति प्रत्यस्य अधिप्रति प्रतिमात्वा प्रतिप्रतित्वा पृथिवी त्वात्वा पृथिवी वेत्तु वेत्तु पृथिवी पृथिवी वेत्तु अधिशमणम् अधिशमणम् वेत्तु वेत्तु अधिशमणम् अधिशमणमस्यस्य अधिशमणम् अधिशमणमसि अधिशमणमित्यधि समणम् वानस्पत्यं वानस्पत्यमस्यसि वानस्पत्यं वानस्पत्यं प्रति प्रतिवानस्पत्यं वानस्पत्यं प्रति त्वात्वा प्रति प्रतित्वा आदित्यास्त्वात्वा आदित्याः स्वत्वगदित्या अदित्यास्त्वग् वेत्तु वेत्तु त्वत्वग् वेत्तु अग्नेरग्नेर्वेत्तु वेत्त्वग्नेः स्तनो स्तनोरग्ने रग्ने स्तनो वाजोऽस्यसि तनो स्तनोरसि वाजो वाजोऽस्यसि वाचः विसर्जनम् विसर्जनम् वाचो वाचो विसर्जनम् विसर्जनम् देवमीतये देवमीतये विसर्जनम् विसर्जनम् देवमीतये विसर्जनमिति विसर्जनम् देवमीतये त्वा त्वा देवमीतये देवमीतये त्वा इति देवमीतये गृह्णामि गृह्णामि त्वा त्वा गृह्णामि गृह्णाम्यद्रिरद्रिर्गृह्णामि गृह्णाम्यद्रिः यस्य द्रिरद्रिरसि वानस्पत्यो वानस्पत्योऽस्य वानस्पत्यः वानस्पत्यस्य स वानस्पत्यो वानस्पत्यस्यः इदमिदगोंसस इदम् इदम् देवेभ्यो देवेभ्य इदमिदम् देवेभ्यः देवेभ्यो हव्यगो हव्यम् देवेभ्यो देवेभ्यो हव्यम् हव्यगो सुषमि सुषमि हव्यगो हव्यगो सुषमि शमिश्व सुषमि सुषमि शमिश्व शमीति सुषमि शमिषगो शमिश्व शमिश्वेषम् शमे शमि समा वद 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 ऊर्जमोर्जम् वद वदोर्जम् ऊर्जमोर्जमोर्जमा वद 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 द्युमद्युमद्वद वद द्युमद् द्युमद्वदत वदत द्युमद्युमद्वदत द्युमदिति द्युमद् वयम् वयम् वदत वदत वयम् वयगो सङ्घातगो सङ्घातम् वयम् वयगो सङ्घातम् सङ्घातञ्जेष्म जेष्म सङ्घातगो सङ्घातञ्जेष्म घातमिति सङ्घातम् येष्म वर्षवृद्धम् वर्षवृद्धम् येष्म जेष्म वर्षवृद्धम् वर्षवृद्धमस्यति वर्षवृद्धम् वर्षवृद्धमसि वर्षवृद्धमिति वर्षावृद्धम् अधिप्रतिप्रत्यस्य अधिप्रति त्वात्वा प्रतिप्रति त्वा वर्षवृद्धम् वर्षवृद्धम् त्वात्वा वर्षवृद्धम् वर्षवृद्धम् वेत्तु वेत्तु वर्षवृद्धम् वर्षवृद्धम् वेत्तु वर्षवृद्धमिति वर्षावृद्धम् वेत्तु पराभूतम् पराभूतम् वेत्तु वेत्तु पराभूतम् पराभूतगो रक्षो रक्षः पराभूतम् पराभूतगो रक्षः पराभूतमिति पराभूतम् पराभूताः पराभूता रक्षो रक्षः पराभूताः रातयः पराभूताः पराभूता रातयः पराभूता इति पराभूताः गो रक्षसा गो रक्षसा मरातयो रातयो रक्षसाम् भागो भागो रक्षसा गो रक्षसाम् भागः भागोऽस्यसि भागो भागोऽसि वायुर्वायुरस्यसि वायुः वायुर्वायुरस्य भोवि विनक्तु देवो देवो विनक्तु विनक्तु देवः देवो देवो महा सविता सविता वो वत्सविता हिरण्यपाणिर्हिरण्यपाणिस्य विता सविता हिरण्यपाणिः हिरण्यपाणिः प्रति प्रति हिरण्यपाणिर्हिरण्यपाणिः प्रति हिरण्यपाणिरिति हिरण्यपाणिः गृह्णातु गृह्णातु प्रति प्रति गृह्णातु गृह्णातु हरिः ఈ రోజుతో ఈ జటాపారాయణ పూర్తి చేస్తూ ఉన్నాం. రేపు సరిగ్గా 9 గంటలకి మళ్ళీ ఈ ప్రారాయణ ప్రారంభమవుతుంది. శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా మళ్ళీ మీ అందరినీ మేము రేపు ఈ పారాయణతో కలుస్తాము. శ్రీయః కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం.